मामि शिवां शान्तामीश्वराद्धशरीरिणी अनाद्यनन्तविभवां मूलप्रकृतिमीश्वरी जन्ममृत्युजरारातीतां जन्ममृत्युजरपहां क्षेत्रज्ञशक्तिनिलयां परमाकाशमध्यगाम् ब्रह्मेन्द्रविष्णुनमितामष्टमूच्याङ्गिनीमयां प्रधानपुरुषातीतां सावित्रीं वेदमातरम् ऋग्यजुस्सामनिलया रुज्वीं कुण्डलिनीं परां विश्वेश्वरीं विश्वमयीं विश्वेश्वरपतिव्रताम् विश्वसंहारकरणीं विश्वमायाप्रवर्तिनीं सर्गस्थित्यन्तकरिणीं व्यक्ताव्यक्तस्वरूपिणीं पाहि मां देवदेवेशी शरणागतवत्सले नान्या गतिर्महेशानि मम त्रैलोक्य त्वं माता मम कल्याणी पिता शिवः सृष्टोऽहं त्रिपुरग्नेन सृष्टयर्धं शङ्करप्रिये विविधा च प्रजा सृष्टा न वृद्धिमुपयान्ति ताः ततः ता प्रजा सर्वा मैथुनप्रभवा किला संवर्धयितुमिच्छामि कृत्वा सृष्टिमतः परं शक्तिनी खलु सर्वासां त्वत्तः सृष्टिप्रवर्तते नैव सृष्टं त्वयि पूर्वं शक्तिनीयुत्कलं शिवे सर्वेषां देहिनां देवी सर्वशक्तिप्रदायिनी त्वमेव नात्र सन्देहस्तस्मात्त्वं वरदा भव मम सृष्टिविवृद्ध्यर्धं मंसेनैकेन शाश्वती मम पुत्रस्य दक्षस्य पुत्री भवशुचि स्मिते प्रार्थिता तदा देवी ब्रह्माणा निपुङ्गवाह एकां शक्तिं भूयोर्मज्य ससद्यात्मसमप्रभाम् आहतां प्रहसंरेक्ष्य देवीं विश्वेश्वरो हरः ब्रह्मणो वचनाद्देवी कुरुतस्य यदेसितुम् आरायशिरसा शम्भोराज्ञां सा परमेश्वरी अभवत्तक्षदुहिता स्वेच्छया ब्रह्मरूपिणी पराशक्तिः शम्भोर्देहं समाविशत् अर्धनानीश्वरो देवो विभाति ह्य नः श्रुतिः ततः प्रभृतिविप्रेन्द्रा मैथुन प्रजाः एवं कदिता कथिता विप्रा देव्याः सम्भूतिरुत्तमा पटेज्यः सुनुयात्वापि सन्ततिस्तस्य वर्धते इति सौरपुराणे पञ्चविंशत्यध्यायान्तर्गतं ब्रह्मकृतौ गौरीस्तोत्रं सम्पूर्णौ मि शिवां शान्तामीश्वराद्धशरीरिणी अनाद्यनन्तविभवां मूलप्रकृतिमीश्वरीं जन्ममृत्युजरारातीतां जन्ममृत्युजरपहां क्षेत्रज्ञशक्तिनिलयां परमाकाशमन्ध्यगाम् ब्रह्मेन्द्रविष्णुनमितामष्टमूच्याङ्गिनीमयां प्रधानपुरुषातीतां सावित्रीं वेदमातरं ऋग्यजुस्सामनिलया मृज्वीं कुण्डलिनीं परां विश्वेश्वरीं विश्वमयीं विश्वेश्वरपतिव्रताम् विश्वसंहारकरणीं विश्वमायाप्रवर्तिनीं सर्गस्थित्यन्तकरिणीं व्यक्ताव्यक्तस्वरूपिणीं पाहि मां देवदेवेशी शरणागतवत्सले नान्या गतिर्महेशानि मम त्रैलोक्य ं माता मम कल्याणी पिता सर्वेश्वर शिवः सृष्टोऽहं त्रिपुरघ्नेन सृष्टयर्धं शङ्करप्रिये विविधा च प्रजा सृष्टा न वृद्धिमुपयान्ति ताः ततः प्रजा सर्वा मैथुनप्रभवा किला संवर्धयितुमिच्छामि कृत्वा सृष्टिमतः परं शक्तिनी खलु सर्वासां त्वत्तः सृष्टिप्रवर्तते नैव सृष्टं त्वयि पूर्वं शक्तिनीयुत्कलं शिवे सर्वेषां देहिनां देवी सर्वशक्तिप्रदायिनी त्वमेव नात्र सन्देहस्तस्मात्त्वं वरदा भव मम सृष्टिविवृद्ध्यर्धं मंसेनैकेन शाश्वती मम पुत्रस्य दक्षस्य पुत्री भवशुचि स्मिते प्रार्थिता तदा देवी ब्रह्माणा निपुङ्गवाह एकां शक्तिं भूयोर्मज्ज स आहतां प्रहसंप्रेक्ष्य देवीं विश्वेश्वरो हरः ब्रह्मणो वचनाद्देवी कुरु तस्य यदेसितौ शिरसा शम्भोराज्ञां सा परमेश्वरी अभवत्तक्षदुहिता स्वेच्छया ब्रह्मरूपिणी पुनराज्यापराशक्तिः शम्भोर्देहं समाविशत् अर्धनादीश्वरो देवो विभाति ति श्रुतिः ततः प्रभृतिविप्रेन्द्रा प्रजाः एवं वः कथिताभिप्रा देव्याः सम्भूतिरुत्तमा पठेज्यः सुनुयापि सन्ततिस्तस्य वर्धति त्वां नमामि शिवां शान्तामीश्वराद्धशरीरिणी अनाद्यनन्तविभवाम् मूलप्रकृतिमीश्वरी जन्म मृत्युजरारातीतां क्षेत्रज्ञशक्तिनिलयाम् क्षेत्रज्ञशक्तिनिलयां परमाकाशमन्ध्यगां प्रधानपुरुषातीताम् प्रधानपुरुषातीतां सावित्रीं वेदमातरम् मृग्यजुस्सामनिलया कुण्डलिनीं पराम् विश्वेश्वरीं विश्वमयीं विश्वेश्वरपतिव्रताम् विश्वसंहारकरणीं विश्वमायाप्रवर्तिनीं सर्गस्थित्यन्तकरिणीं व्यक्ताव्यक्तस्वरूपिणी पाहि मां देवदेवेशी शरणागतवत्सले नान्यागतिर्महेशानि दे। मम त्रैलोक्यचिन्दिते त्वं माता मम कल्याणी पिता सर्वेश्वर शिवः सृष्टोऽहं त्रिपुरग्नेन सृष्ट्यर्थं शङ्करप्रिये विविधा च प्रजा सृष्टा न वृद्धिमुपयान्ति ताः ततः परं प्रजा सर्वा मैथुनप्रभवा किल संवधयितुमिच्छामि कृत्वा सृष्टिमतः परम् शक्तिनी खलु सर्वासां त्वत्तः सृष्टिप्रवर्तते नैव सृष्टं त्वयि पूर्वं शक्तिनीयुत्कलं शिवे सर्वेषां देहिनां देवी सर्वशक्तिप्रदायिनी त्वमेव नात्र त्वं वरदा भव मम सृष्टिविवृद्ध्यर्थं मंसेनैकेन शाश्वती मम पुत्रस्य दक्षस्य पुत्री भव शुचि प्रार्थिता तदा देवी ब्रह्माणां एकां शक्तिं भूयोर्मज्य ससद्यात्मसमप्रभाम् आहतां प्रहसंरेक्ष्य देवीं विश्वेश्वरो हरः ब्रह्मणो वचनाद्देवी कुरुतस्य आदाय शिरसा शम्भोराज्ञां सा परमेश्वरी अभवत्तक्षदुहिता स्वेच्छया ब्रह्मरूपिणी पुनराज्यापराशक्तिः शम्भोर्देहं समाविशत् अर्धनानीश्वरो देवो विभातीति ति श्रुतिः प्रभृतिविप्रेन्द्रा प्रजाः एवं वह कथिता विप्रा देव्याः सम्भूतिरुत्तमा पठेः सुनुयाद्वापि सन्ततिस्तस्य वर्धते इति सौरपुराणे पञ्चविंशत्यध्यायान्तर्गतं ब्रह्मकृतौ गौरीस्तोत्रौ सम्पूर्णौ मि शिवां शान्तामीश्वराद्धशरीरिणी अनाजनन्तविभवां मूलप्रकृतिमीश्वरी जन्ममृत्युजरारातीतां जन्ममृत्युजरपहां क्षेत्रज्ञशक्तिनिलयाम् परमाकाशमन्ध्यगाम् ब्रह्मेन्द्रविष्णुनमितामष्टमूच्याङ्गिनीमयां प्रधानपुरुषातीतां सावित्रीं वेदमातरम् ऋग्यजुस्सामनिलया रुज्वीं कुण्डलिनीं परां विश्वेश्वरीं विश्वमयीं विश्वेश्वरपतिव्रताम् विश्वसंहारकरणीं विश्वमायाप्रवर्तिनीं सर्गस्थित्यन्तकरिणीं व्यक्ताव्यक्तस्वरूपिणीं पाहि माम् देवदेवेशी शरणागतवत्सले नान्यागतिर्महेशानि मम त्रैलोक्य त्वं माता मम कल्याणी पिता सर्वेश्वर शिवः सृष्टोऽहं त्रिपुरग्नेन सृष्ट्यर्थं शङ्करप्रिये विविधा च प्रजा सृष्टा न वृद्धिमुपयान्ति ताः ततः प्रजा सर्वा मैथुनप्रभवा किला संवर्धयितुमिच्छामि कृत्वा सृष्टिमतः परं शक्तिनी खलु सर्वासां त्वत्तः सृष्टिप्रवर्तते नैव सृष्टं त्वयि पूर्वं शक्तिनीयुत्कलं शिवे सर्वेषां देहिनां देवी सर्वशक्तिप्रदायिनी त्वमेव नात्र सन्देहस्तस्मात्त्वं वरदा भव मम सृष्टिविवृद्ध्यर्धं मंसेनैकेन शास्विते मम पुत्रस्य दक्षस्य पुत्री भवशुचि स्मि प्रार्थिता तदा देवी ब्रह्माणा निपुङ्गवाह एकां शक्तिं भूयोर्मज्य स आहतां प्रहसंप्रेक्ष्य देवीं विश्वेश्वरो हरः ब्रह्मणो वचनाद्देवी कुरुतस्य आदाय शिरसा शम्भोराज्ञां सा परमेश्वरी अभवत्तक्षदुहिता स्वेच्छया ब्रह्मरूपिणी पुनराज्यापराशक्तिः शम्भोर्देहं समाविशत् अर्धनानीश्वरो देवो विभातीति ति श्रुतिः ततः प्रभृतिविप्रेन्द्रा प्रजाः एवं वः कथिताभिप्रा देव्याः सम्भूतिरुत्तमा पटेत्यः सुनुयाद्वापि सन्ततिस्तस्य वर्धते इति सौरपुराणे पञ्चविंशत्यध्यायान्तर्गतं ब्रह्मकृतौ गौरीस्तोत्रौ सम्पूर्णौ